नमो नमः। शुभोदयम्। एषः मम उद्याने जलसेबवृक्षः अस्ति। अयं वृक्षः 5 वर्षीयः अस्ति। एतस्य वृक्षस्य पुष्पाणि समूहेषु दृश्यन्ते। पश्यन्तु, फलानि घण्टाकाराणि भवन्ति। एतत् फलं तरबूजफलवत् अत्यन्तं जलयुक्तं भवति। नमस्संस्कृताय। नमो नमः। शुभोदयम्। एषः मम उद्याने जलसेबवृक्षः अस्ति। अयं वृक्षः 5 वर्षीयः अस्ति। एतस्य वृक्षस्य पुष्पाणि समूहेषु दृश्यन्ते। पश्यन्तु, फलानि घण्टाकाराणि भवन्ति। एतत् फलं तरबूजफलवत् अत्यन्तं जलयुक्तं भवति। नमस्संस्कृताय।